श्री विश्वकर्मा स्तुतिः। पंचवक्त्रं जटाजूटं पंचादश विलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकं अघोरं रक्तवर्णं तत्पुरुषं पीतवर्णकं ईशानं श्यामवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतिनं रुद्राक्षमालाभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिकं डमरुं वीणां बाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेव महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यशुरैरपि सर्वविघ्नहरं देवं सर्वावज्ञाविवर्जितम् आहुं प्रजानां भक्ता नाम्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्माहिताय च। ॐ विश्वकर्माय नमः। पंचवक्त्रं जटाजूटं पंचादश विलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकं अघोरं रक्तवर्णं तत्पुरुषं पीतवर्णकं ईशानं श्यामवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतिनं रुद्राक्षमालाभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिकं डमरुं वीणां बाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेव महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यशुरैरपि सर्वविघ्नहरं देवं सर्वावज्ञाविवर्जितम् आहुं प्रजानां भक्ता नाम्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्माहिताय च। ॐ विश्वकर्माय नमः। पंचवक्त्रं जटाजूटं पंचादश विलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकं अघोरं रक्तवर्णं तत्पुरुषं पीतवर्णकं ईशानं श्यामवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतिनं रुद्राक्षमालाभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिकं डमरुं वीणां बाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेव महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यशुरैरपि सर्वविघ्नहरं देवं सर्वावज्ञाविवर्जितम् आहुं प्रजानां भक्ता नाम्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्माहिताय च। ॐ विश्वकर्माय नमः। पंचवक्त्रं जटाजूटं पंचादश विलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकं अघोरं रक्तवर्णं तत्पुरुषं पीतवर्णकं ईशानं श्यामवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतिनं रुद्राक्षमालाभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिकं डमरुं वीणां बाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं
सर्वजीवदयापरं देवदेव महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्सुरैरपि सर्वविघ्नहरं देवं सर्वावज्ञाविवर्जितम् आहुं प्रजानां भक्ता नाम्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्माहिताय च। ॐ विश्वकर्माय नमः। पंचवक्त्रं जटाजूटं पंचादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत्पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकम् दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतिनं रुद्राक्षमालाभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिकं डमरुं वीणां बाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेव महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्सुरैरपि सर्वविघ्नहरं देवं सर्वावज्ञाविवर्जितम् आहुं प्रजानां भक्ता नाम्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्माहिताय च। ॐ विश्वकर्माय नमः। पंचवक्त्रं जटाजूटं पंचादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत्पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकम् दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतिनं रुद्राक्षमालाभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिकम् डमरुं वीणां बाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेव महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्सुरैरपि सर्वविघ्नहरं देवं सर्वावज्ञाविवर्जितम् आहुं प्रजानां भक्ता नाम्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्माहिताय च। ॐ विश्वकर्माय नमः। पंचवक्त्रं जटाजूटं पंचादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत्पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकम् दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतिनं रुद्राक्षमालाभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिकम् डमरुं वीणां बाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेव महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यस्सुरैरपि सर्वविघ्नहरं देवं सर्वावज्ञाविवर्जितम् आहुं प्रजानां भक्ता नाम्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्माहिताय च। ॐ विश्वकर्माय नमः। पंचवक्त्रं जटाजूटं पंचादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत्पुरुषं पीतवर्णकम्
ईशानं श्यामवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतिनं रुद्राक्षमालाभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिकं डमरुं वीणां बाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेव महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यशुरैरपि सर्वविघ्नहरं देवं सर्वावज्ञाविवर्जितम् आहुं प्रजानां भक्ता नाम्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्माहिताय च। ॐ विश्वकर्माय नमः। पंचवक्त्रं जटाजूटं पंचादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत्पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतिनं रुद्राक्षमालाभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिकं डमरुं वीणां बाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेव महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यशुरैरपि सर्वविघ्नहरं देवं सर्वावज्ञाविवर्जितम् आहुं प्रजानां भक्ता नाम्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्माहिताय च। ॐ विश्वकर्माय नमः। पंचवक्त्रं जटाजूटं पंचादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत्पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतिनं रुद्राक्षमालाभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिकं डमरुं वीणां बाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेव महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यशुरैरपि सर्वविघ्नहरं देवं सर्वावज्ञाविवर्जितम् आहुं प्रजानां भक्ता नाम्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्माहिताय च। ॐ विश्वकर्माय नमः। पंचवक्त्रं जटाजूटं पंचादशविलोचनं सद्यो जाताननं श्वेतं वामदेवं तु कृष्णकम् अघोरं रक्तवर्णं तत्पुरुषं पीतवर्णकम् ईशानं श्यामवर्णं च शरीरं हेमवर्णकं दशबाहुं महाकायं कर्णकुण्डलमण्डितं पीताम्बरं पुष्पमाला नागयज्ञोपवीतिनं रुद्राक्षमालाभरणं व्याघ्रचर्मोत्तरीयकम् अक्षमालां च पद्मं च नागशूलपिनाकिकं डमरुं वीणां बाणं च शङ्खचक्रकरान्वितं कोटिसूर्यप्रतीकाशं सर्वजीवदयापरं देवदेव महादेवं विश्वकर्म जगद्गुरुं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यशुरैरपि
सर्वविघ्नहरं देवं सर्वावज्ञाविवर्जितम् आहुं प्रजानां भक्ता नाम्यन्तं भक्तिपूर्वकं सृजन्तं विश्वकर्माणं नमो ब्रह्माहिताय च। ॐ विश्वकर्माय नमः इति श्री विश्वकर्मा स्तोत्रं सम्पूर्णम्।